सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। विवेकः जयति सर्वदा। प्राचीनकालस्य कथा इयं। कस्मिंश्चित् ग्रामे कश्चन वणिक् निवसति स्म। महादौर्भाग्यमासीत् अस्य। कस्मादपि धनिकात् स्वीकृतम् आसीतनेन ऋणम्। सः ऋणदाता धनिकः, वृद्धः, क्रूरश्च दृश्यते स्म। वणिक्कन्यायां लुब्धः धनिकः वणिजम् उक्तवान्, यदि भवतः रूपवती कन्या मां परिणयेत् तर्हि भवान् ऋणात् मुक्तः भविष्यति। एतत् श्रुत्वा वणिक् तस्य कन्या च अतीव चिन्ताकुलौ। ऋणदाता पुनः वणिजम् अकथयत्, अहं कस्मिंश्चित् स्यूते एकं श्वेतम् अन्यं कृष्णं च शिलाखण्डं निक्षिपामि। अनया भवतः कन्यया ततः कश्चन शिलाखण्डः चेतव्यः। कृष्णे शिलाखण्डे चिते सा मम भार्या भविष्यति। तस्याः पिता भवान् च ऋणात् मुक्तः जायते। तया श्वेते शिलाखण्डे चिते विवाहं विनापि भवान् ऋणात् मुक्तः जायते। परं यदि तया शिलाखण्डचयनमेव न अङ्गीक्रियेत तर्हि तु भवान् कारागारे क्षिप्तः भवेत्। एतदवसरे ते सर्वे उद्याने शिलाखण्डाच्छादितपथे एव तिष्ठन्ति स्म। सम्भाषणरतेन धनिकेन अवनम्य द्वौ शिलाखण्डौ चितौ यौ कृष्णौ एव आस्ताम्। सूक्ष्ममत्या कन्या तु इदम् अवलोकितम् आसीत्। ततः सः धनिकः तां कन्यामवदत्, शिलाखण्डमेकं चिनु इति। सा कन्या स्यूते हस्तं निधाय कञ्चन शिलाखण्डं स्वीकृतवती। भयकातरा सा सहस्रकम्पं शिलाखण्डं तत्रैव अपातयत्। भूमौ अनेन शिलाखण्डाः आसन् एव। तेषु बहुषु शिलाखण्डेषु अन्यतमः अभवत् तया पातितः शिलाखण्डः अपि। ततः सा धनिकमकथयत्, अहो कियत् अपाटवं मम। अस्तु तावत्, स्यूते कः शिलाखण्डः अवशिष्टः इति यदि भवान् परिशीलयेत् तर्हि वक्तुं पारयेत् यत् मया कः चितः आसीत् इति। स्यूते आसीत् कृष्णवर्णः शिलाखण्डः, अतः कन्यया श्वेतः एव शिलाखण्डः चितः इति अङ्गीकरणम् अनिवार्यम् अभवत्। यदि एतत् धनिकेन न अङ्गीक्रियेत तर्हि तस्य वञ्चना प्रकटिता भवेत्। अतः सः अङ्गीकृतवान् यत् कन्यया पातितः शिलाखण्डः श्वेतः एव इति। तस्मात् वणिक् ऋणात् मुक्तः अभवत्। तया दक्षया कन्यया उपायेन व्यवहृत्य अपायं निवार्य इष्टम् अपि साधितम् आसीत्।